ब्रह्माजज्ञानं प्राथमं पुरस्ताद्विषीमदस्सुरुचो येन आवह सबुध्निया उपमास्य विष्ठाः सतश्च योनिमसतश्च विवाह इयं पित्र्या राष्ट्रे त्वग्रे प्रथमाया जनुषे भुवनेष्ठाः तस्मा एतं सुरुचं वारमह्यं घर्मं श्रीणन्तु प्रथमाया धास्यवे प्रयोजज्ञे विद्वानस्य बन्धुर्विश्वादेवानां जनेमा विभक्ति ब्रह्मः ब्रह्माण उज्जाभारमध्यान्नीचैरुच्चैस्वधा अभिप्रतस्थौ स हि दिवः स पृथिव्या ऋतस्था मही क्षेमं रोदसी अस्कभायतौ महान् मही अस्कभायद्विजातोऽद्यां सद्मपार्थिवं च रजाः सबुध्न्यादाश्रजनुषोऽभ्यग्रं बृहस्पतिर्देवता तस्या सम्राट् अहर्यच्छुक्रं ज्योतिषो जनिष्ठा दद्युमन्तो विवासन्तु विप्राः नूनं तदस्य काव्यो हीनोति महो देवस्य पूर्व्यस्य धाम एष जज्ञे बहुभिः साकमित्था पूर्वे अर्धे विषेते स सन्नु योऽथर्वाणं पितरं देवबन्धं बृहस्पतिन्नमसा वाच गच्छाद त्वं विश्वेषाञ्जनिता यथा सः कविर्देवो न दभायत्स्वधावान् य आत्मदा बालदा यस्य विश्वा उपासते प्रशिषं यस्य देवाः यो शेषेद्दिपदो यश्चतुष्पदः कस्मै देवायाः विषा विधेम यः प्राणतो निमिषतो माहित्वैको राजा जगातो बभूव यस्य छायामृतं यस्य मृत्युः कस्मै देवायाः विषा विधेम यं क्रन्दासी अवातश्चष्कभानेभियसाने रोदासी अह्वायेथां यस्यासो पन्थारजासो विमानः कस्मै देवायाः विषा विधेम यस्यद्यौरुर्वी पृथिवी च मही यस्याद उर्वान्तरिक्षम् यस्यासो सूरो वितातो महित्वा कस्मै देवायाः विषा विधेम यस्य विश्वे हिमवन्तो महित्वा सामुद्रे यस्य रसामिदाहुः इमाश्च प्रदेशो यस्य बाहू कस्मै देवायाः विषा विधेम आपो अग्रे विश्वामावन्गर्भं दधाना अमृतार्दज्ञाः यासो देवेष्वधि देव आसीत् तस्मै देवायाः विषा विधेम हिरण्यगर्भः समावर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीमुतद्यां कस्मै देवायाः विषा विधेम आपो वत्सञ्जनयन्तीर्गर्भमग्रे समैरयन् तस्योदजायमानस्योऽल्वा आसीद्धिरण्ययः कस्मै देवाय अविषा विधेम उदितस्त्रयो अक्रमन् व्याघ्रः पुरुषो वृकाः हिरुग्ययन्ति सिन्धावो हिरुग्देवो वनस्पतिर्हिरुङ्नमन्तु शत्रावः परेणैतु पथा वृकः परमेणो ततस्कारः परेण दत्वधीरज्जुः परेणाघायुरर्षसतु अक्ष्यौचते मुखं च देव्याघ्रजं भयामसि आत्सर्वान् विंशतिन्नखान् व्याघ्रं दत्वतां वयं प्राथमञ्जं भयामसि आदुष्टेन मथो अहिंयातु धानमथो वृकम् यो अद्यस्तेन आयाति स संविष्टो अपायति पथामापध्वंसेनैत्विन्द्रो वज्रेण हन्तुतम् मूर्णा मृगस्य दन्ता अपि शीर्णा उपृष्टयाः निमृक्ते गोधा भावतु नीचा यच्छषयुर्मृगः यत्संयमो न वियामो वियामो यन्न संयमाः इन्द्रजासो मजा आथर्वणमाशिव्याघ्रजं भानम् यान् त्वा गन्धर्वो अखानद्वरुणाय मृतभ्राजे तान् त्वा वयं खानामस्योषाधिं शेपहर्षाणीम् उदुषा उदुसूर्य उदिदं मामकं वचाः
उदे जदप्रजापादलवृषा शुष्मेण वाजिना यथास्मते विरोहातोऽभितप्तमिवानाति ततस्ते शुष्मावत्तरमियङ्ग्रेणोत्तोषाधिः उच्छुष्मौषाधीनां सारर्षभाणां सम्पुंसामिन्द्रवृष्ण्यामस्मिन् ध्येयितनुवशिन् अपां रसः प्रथमजोऽथो वनस्पतीनाम् उत सोमस्य भ्राता सुतार्षमासि वृष्ण्यम् अद्याग्ने अद्य सावितरद्य देवि सरस्वती अद्यास्य ब्रह्मणस्पते धनुरिवातानयापसाः आहन्तानोमि ते पशो अधिज्यामेव धन्वानि क्रमस्वर्षा इव रोहितमनावग्लायता सदा अश्वस्याश्वतरस्याजस्य पेत्वस्य च अथर्षभस्य एवाजास्तानस्मिन् ध्येहितनुवशिन् सहस्रशृङ्गो वृषभो यः सा मुद्रा दुदाचारत तेनासहस्येनावयन् निजनान् स्वापयामसि न भूमिं वातो अतिवातिनाति पश्यति कश्चन स्त्रियश्च सर्वा स्वापयशु नश्चेन्द्र सखाचरन् प्रोष्ठेशयास्तल्पेशया नारीर्या वह्यशीवारीः स्त्रियो याः पुण्या गन्धयस्ताः सर्वाः स्वापयामसि एजादे जदजग्रभं चक्षुः प्राणमाजग्रभम् सर्गान्यजग्रभं सर्वारात्रीणामपि शर्वरे यास्ते यश्चराति यश्च तिष्ठन् विपश्यति तेषां सन्दधमो अक्षीणि यथेदं हर्म्यं तथा स्वप्तो माता स्वप्तो पिता स्वप्तुष्वा स्वप्तो विश्वतिः स्वपन्वस्यै ज्ञातयः स्वप्त्वयमभितो जनाः स्वप्ना स्वप्नाभिकरणेन सर्वन्यश्वापयाजनम् ओत्सूर्यमन्यान् स्वापया विषञ्जागृतादहमिन्द्र इवारिष्टो अक्षीतः ब्राह्मणो जज्ञे प्रथमो दशाशीर्षो दशास्यः स सोमम् प्रथमः पापौ स चकारारसं विषम् यावतीद्या वा पृथिवीवारिम्णा यावत् सप्तसिन्धावो वितष्ठिरे वाचं विषस्य दूषाणीन्दामितो निरवादिशम् सुपर्णस्वाकरुत्मान् विषप्रथममावयत् नामी मदो नारूरूप उदास्मा अभवः पितुः यस्तास्यत्पञ्चाङ्गुर्वक्राच्चिदधिधन्वानः अवस्कम्भस्य शल्यान्निरावोचमहं विषम् शल्याद्विषन्निरावोचम् प्राञ्जनादुतपर्णधेः अपाष्टाच्छृङ्गात् कुल्मालान्निरावोचमहं विषम् अरसस्ता इषो शल्योऽथो ते अरसं विषम् उतारसस्य वृक्षस्य धनुष्टे अरसारसम् ये अपीषन्ये अदीहन्याशन्ये अवासृजन् सर्वे ते वध्रायः कृता वध्रिर्विषगिरः कृतः वध्रायस्ते खनितारो वध्रिस्त्वमस्योषधे वध्रिः सपर्वातो गिर्यतो जातमिदं विषम् वारिदं वारयातै वर्णावत्यामधि तत्रामृतस्यासिक्तं तेना ते वारये विषम् अरसं प्राच्यं विषमारसं यदुदीच्यम् अथेदमाधराच्यं करम्भेण विकल्पते करम्भं कृत्वा तिर्यं बीभस्पाकमुदारथिं क्षुधाकिलत्वा दुष्टनो जक्षिवांसनरूरूपः वितेमदं मदावदिशरमिव पातयामसि प्रत्वाचरमिव एषन्तं वचसा स्थापयामसि परिग्रामामिवाचीतं वचसा स्थापयामसि तिष्ठा वृक्ष इव स्थान्यभ्येघातेन रूरूपः पवस्तैस्त्वा पर्यक्रीडन् दूरुषेभिरजिनैरुत प्रक्रीरासि त्वमोषधेभ्रीघातेन रूरूपः
अनाप्ता एव प्रथमायानि कर्माणि जकृरे वीरान्नो अत्र मादाभन्तद्वा एतत् पुरोदधे भूतो भूतेषु भयादधाति स भूतानामधिपतिर्बभूव तस्या मृत्युष्टारतिराजसूयं स राजा राज्यमनो मन्यतामिदम् अभिप्रेहि मापवेन उग्रश्चेत्ता स पद्मः आदिष्ठमित्रवर्धनतुभियं देवा अधिब्रवन् आदिष्ठन्तं परिविश्वे अभूषं श्रियं वसानश्चरति स्वरोचिः महत्तद् विष्णो असुरस्य नामा विश्वरूपो अमृतानितस्थौ व्याघ्रो अधिवैयाघ्रे विक्रमस्वदिशो महीः विशस्त्वा सर्वा वाञ्छन् द्वापो दिव्याः पयस्वतीः या आपो दिव्याः पयसा मदन्त्यन्तरिक्ष उपा पृथिव्याम् तासां त्वा सर्वासामपामभिषिञ्चामि वर्चसा अभित्वा वर्चसासि चन्नापो दिव्याः पयस्वतीः यथा सोमित्रवर्धानस्तथा त्वा सविताकारद एना व्याघ्रं वर्षस्व जाना सिंहं हिन्वन्ति महते सौभागाय समुद्रन्न सुभवस्तस्थिवां सम्मर्मर्यन्ते द्वीपिनामप्सु वा अन्तः ये हि जीवन्त्रायमाणं पर्वतस्यास्य क्षयम् विश्वेभिर्देवैर्धत्तं परिधिर्जीवनायकम् परिपाणं पुरुषाणां परिपाणं गवामसि अश्वानामर्वतां परिपाणायतस्थिषे उतासि परिपाणं यातु जम्भानमाञ्जन उदामृतस्य त्वं वेत्थाथो असि जीवभोजानमथो हरितभेषजम् यस्याञ्जनप्रसर्पस्य गामङ्गं परुष्परुः ततो यक्ष्मं विवाधस उग्रो मध्यमशीरिव नैनं प्राप्नोति शपथो न कृत्यानाभिशोचनम् नैनं विष्कन्धमश्नुते यस्त्वाभिभर्त्याञ्जन आसन्मन्द्रा दुःस्वप्न्या दुष्कृताच्छमाला दुदा दुर्हादश्चक्षुषो घोरात् तस्मान्नः पाह्याञ्जन इदं विद्वानाञ्जन सत्यं वक्ष्यामि नानृतम् सनेयमश्वङ्गामहमात्मानन्दवः पूरुष त्रयोदासाञ्जनस्य तग्मा बलास आदहिः वर्षिष्ठः पर्वतानां त्रिककुन्नामते पिता यदाञ्जानन्त्रैककुदं जातं हिमवातस्परि यातोंश सर्वाञ्जम्बयत् सर्वाश्च यातु धान्याः यदि वा चित्रैककुलं यदि यामुनमुच्यसे उभेते भद्रेणां नीताभ्यान्नः पाह्याञ्जन वाताज्जातो अन्तरिक्षाद्विद्युतो ज्योतिषस्परि स नो हिरण्यजा शङ्खः कृशानः पात्वं हासः यो अग्रतो रोचनानां समुद्रादधिजज्ञिषे शङ्खेन हत्वा रक्षां सद्रिणो विषाहामहे शङ्खेनामी वा ममादिं शङ्खेनोत सदान्वाः शङ्खो नो विश्वभेषजः कृशानः पात्वं हासः दिविजातः समुद्रजः सिन्धुतस्पर्याभृतः स नो हिरण्यजा शङ्ख आयुष्प्रतराणो मणिः समुद्राज्जातो मणिर्वृत्राज्जातो दिवाकरः सो अस्मान् सर्वदः पातु हेत्यादेवासुरेभ्यः हिरण्यानामेको शिशो मा त्वमभिजज्ञिषे रथे त्वमासि दर्शत ईषु धौरोचनस्त्वं प्रण आयुंषि दार्शत देवानामस्थिकृशानं बभूव तदात्मन्वच्चारत्यप्सु वा अन्तः तत्ते बध्नाम्यायुषे वर्चसे बलाय
दीर्घायुत्वाय शतशारदायकार्षणस्त्वाभिरक्षतु अनड्वान्दाधार पृथिवीम दद्यामनड्वान्दाधारोर्वान्तरिक्षम् अनड्वान्दाधार प्रतिशषडुर्वीरानड्वान् विश्वं भुवनमाविवेश अनड्वानिन्द्रः स पशुभ्यो विजष्टे त्रयाञ्चक्रो विमीमीते अध्वानः भूतं भविष्यद्भुवनाध्वानः सर्वादेवानाञ्चरदिव्रतानि इन्द्रो जातो मनुष्येष्वन्तर्घर्मस्तप्तश्चरतिशोषु जानः सुप्रजा संस उदारेण सर्षद्यो नाश्नीयादा नडुः विजानन् अड्वान् दूहे सुकृतस्य लोक ऐनम् व्यायाय पवमानः पुरस्ताद् पर्जन्यो धारा मरुत ऊधो अस्य यज्ञः पयो दक्षिणादोः अस्य यस्य नेशे यज्ञपादिर्न यज्ञो नास्य दातेशेन प्रादिग्रहीता यो विश्वजित् विश्वभृद्विश्वकर्मा घर्मन्नो ब्रूतयतमश्च दुष्पाद् येन देवा स्वरारुरुर्हित्वा शरीरममृतस्य नाभिम् तेनागेष्म सुकृतस्य लोकम् घर्मस्य व्रतेन तपसा यशस्य वाः इन्द्रो रूपेणाग्निर्वहेण प्रजापतिः परमेष्ठी विराड् विश्वानरे अक्रमद वैश्वानरे अक्रमद नडो ह्यक्रमद सोदृंहयत सोधारयत मध्या मे तदा नडुः यत्रैषवः आहितः एतावादस्य प्राचीनय्यावान् प्रत्यङ् समाहितः यो वेदा नडुः दोहान् सप्तानुपदस्वतः प्रजाञ्च लोकञ्चाप्नोति तथा सप्तऋषयो विदुः पद्भिः सेदिमा वक्रामन्निराञ्जङ्घाभिरुत्खितन् श्रमेणानड्वान् कीलालङ्कीनाशश्चाभिगच्छतः द्वादश वा एता रात्रीरवृत्या आहुः प्रजापतेः तत्रो वा ब्रह्मयो वेद तद्वा आनडुः व्रतम् दुहे सायं दुहे प्रातर दुहे मध्यं दीनं परि दोहाये अस्य संयन्दितान् विद्मानुपदस्वतः रोहण्यसि रोहण्यस्थनश्चिन्नस्य रोहाणी रोहयेदमारुन्धति यत्ते रिष्टं यत्ते द्युतमस्ति पेष्टरन्त आत्मनि धाता तद्भद्रया पुनः सन्दधत्परुषा परुः सन्ते मज्जा मज्ञा भावतु समूते परुषा परुः सन्ते मांसस्य विस्रस्तं समस्थ्यभिरोहतु मज्जा मज्ञा सन्धीयतां चर्माणा चर्मारोहतु असृक्ते अस्थिरोहतु मांसं मांसेनारोहतु लोमलोम्ना सङ्कल्पया त्वचा सङ्कल्पया त्वचम् असृक्ते अस्थिरोहदुच्छिन्नं सन्धेह्योषधे स उत्तिष्ठ प्रेहि प्रद्रावरध सुजग्रसूपविस्सुनाभिः प्रतिष्ठोर्ध्वः यदि कर्तं पादित्वासं शश्रे यदि वाश्मा प्रहृतो जघाना ऋभूरथस्येवाङ्गानि सन्दाधत्परुषा परुः उत देवाहितं देवा उन्ना यथा पुनः उतागश्चकृषं देवा देवा जीव यथा पुनः द्वाभिमौ वातौ वात सिन्धोरापरावताः दक्षन्ते अन्या वातु विया अन्यो वातु यद्रपाः आवातवाहि भेषजं विवातवाहि यद्रपाः त्वं हि विश्वभेषज देवानां दूतैयसे त्रायन्दामिमं देवास्त्रायन्दामरुदाङ्गणाः त्रायन्दां विश्वाभूतानि यथा यमारवा असद आत्वागमं सन्तातिभिरथो अरिष्टदातिभिः
दक्षन्द उग्रमाभारिषम्बरायक्ष्मम् सुभामिदे अयम् मे हस्तो भगवान् अयम् मे भगवत्तरः अयम् मे विश्वभेषजोऽयम् शिवाभिमर्शनः हस्ताभ्याम् दशशाखाभ्याम् जुह्वा वाचः पूरोगवी ओ नाम यत्नभ्यामस्ताभ्याम् दाभ्याम् द्वाभिभृशामसि अजो ह्या अग्निरदानिष्टशोकात्सो अपश्यज्जनितारमग्रे तेना देवा देवतामग्रायन्ते नरोहानुरुहुर्मेध्यासः क्रमध्वमग्निना नाकमुख्यानस्तेषु विभ्रातः दिवस्पृष्ठम् सर्गत्वा मिश्रा देवे वीराध्वम् पृष्ठात् पृथिव्या अहमन्तरिक्षमारुहमन्तरिक्षाद्दिवमारुहम् दिवो नाकस्य पृष्ठात् स्वार्ज्योतिरगामहम् स्वार्यन्तो नापेक्षन्त आद्याम् रोहन्ति रोदसी यज्ञय विश्वदोधारम् सुविद्वांसोविते निरे अग्ने प्रेयि प्रथमो देवतानां चक्षुर्देवानामुत मानुषाणाम् यक्षमाणा मृगो विश्वजोषा सर्वयन्तु यजमाना स्वस्ति अयमानजिमि पयासाघृतेन दिव्यं सुपर्णं पायसं बृहन्तम् तेनागेष्म सुकृतस्य लोकं स्वरारोहन्तो अभिनाकमुत्तमम् पञ्चौदनम् पञ्चभिरङ्गुलेभिर्दर्योधार पञ्चधैतमो धनम् प्राच्यां दिशि शिरो अजस्याधेहि दक्षिणायां दिशि दक्षिणां देहि पार्श्वम् प्रतीच्यां दिशि भसदामस्य धेयुत्तरस्यां दिश्युत्तरं देहि पार्श्वम् ऊर्ध्वायां दिशियाजस्यानुगन्धेहि दिशि ध्रुवायां धेहि पाजस्यामन्तरिक्षे मध्यतो मध्यामस्य श्रितमजं श्रितया प्रोर्णोहि त्वचा सर्वैरङ्गैः सम्भृतं विश्वरूपम् स उत्तिष्ठेतो अभिनाकामुत्तमम् पद्भिश्चतुर्भिः प्रतिष्ठदिक्षु समुत्पादन्तु प्रदिशो नभस्वती समभ्राणि वातजूतानि यन्तु स्महर्षभस्य न दातो नभस्वतो वाश्रापः पृथिवीन्तर्पयन्तु समीक्षयन्तु तविषा सुदानवोपाम्रसा ओषधीभिः सजन्ताम् वर्षस्य सर्गामहयन्तु भूमिम् पृथक् जायन्तामूषाधयो विश्वरूपाः समीचय स्वगायातो नभांस्यपाम् वेगासः पृथक् उद्बीजन्ताम् वर्षस्य सर्गामहयन्तु भूमिम् पृथक् जायन्ताम् वीरुधो विश्वरूपाः गणास्त्वोपगायन्तु मारुताः पर्जन्यघोषिणः पृथग् सर्गा वर्षस्य वर्षातो वर्षन्तु पृथिवीमनो उदीरयतमरुतः समुद्रतस्त्वेषो अर्को नभ उत्पातयाथ महर्षभस्य न दातो नभस्वतो वाश्रापः पृथिवीन्तर्पयन्तु अभिक्रन्दस्तनयार्दयो दधिम् भूमिम् पर्जन्यपयासा समन्धि त्वया सृष्टम् बाहुलमैतो वर्षमाशारैषि कृशगूरे त्वस्तम् संवोवन्तु सुदानव उत्साह अजगर उत मरुद्भिः प्रच्युता मेघा वर्षन्तु पृथिवी मनो आशामाशां विद्यो ततां वातावान्तु दिशो दिशः मरुद्भिः प्रच्युता मेघाः संयन्तु पृथिवी मनो आपो विद्युदभ्रं वर्षं संवोवन्तु सुदानव उत्साह अजगर उत मरुद्भिः प्रच्युता मेघाः प्रावन्तु पृथिवी मनो
अपामग्निस्तनुभिः संविधानो य ओषाधीनामधिपा बभूव स नो वर्षं वानुताञ्जातवेदा प्राणं प्रजाभ्यो अमृतं दिवस्परि प्रजापदिः सलिलादा समुद्रादाप ईरयन्नु दधिमर्दयादि प्रप्यायतां वृष्णो अश्वस्य रेतोर्वाङ्गेतेन स्तनयित्मुनेहि अपो निषिञ्चन्नसूरः पिता नश्वसन्तु गर्गरा अपां वारुणावनीचीरपसृज वदन्तु वृष्णीबाहवो मण्डूका इरिणानु संवत्सरं शशयाना ब्राह्मणा व्रतचारिणः वाचं पर्जन्याजिन्विधां प्रमण्डूका अवादिषु उपप्रवादमण्डूके वर्षमावदधातुरि मध्ये ह्रदस्य प्लवस्व विगृह्य चतुरः पदः खण्वखायि खैमखायि मध्ये ददुरि वर्षं वानध्वं पितरो मरुतां मना इच्छत महान्तं कोशमुद चाभिषिञ्च स विद्युतम् भावतु वातु वाताः तन्वता यज्ञं बहुधा विसृष्टा आनन्दिनी रोषाधयो भवन्तु बृहन्नेषामधिष्ठाता अन्तिकादेव पश्यति यस्तायन्मन्याते चरन् सर्वं देवा इदं विदुः यस्तिष्ठाति चरादि यश्च वञ्चाति यो निलायञ्चरादि यः प्रथतङ्गमम् द्वौ सन्निषद्ययन्मन्त्रये ते राजा तद्वेदवरुणस्तृतीयाः उदेयम् भूमिर्वरुणस्य राज्ञा उतासौ द्यौर्बृहती दूरे अन्ता उतो समुद्रौ वरुणस्य कुक्षी उतास्मिन्नल्प उदके निलीनः उदयोद्यामाति सर्वात् परस्तान्न समुच्यातै वरुणस्य राज्ञाः दिवस्पशः प्रचारन्ति रमस्य सहस्राक्षा अधिपश्यन्ति भूमिम् सर्वं तद्राजा वरुणो विजष्टे यदन्तरारोदासी यत्परस्तात् सङ्ख्याता अस्य निमिषो जनानामक्षानि वश्वघ्नि निमीनोति तानि एते पाशा वरुण सप्त सप्तत्रेधा तिष्ठन्ति विशेषारुषन्तः छिनन्तु सर्वे अनृतं वदन्तं यः सत्यवाद्यतितं सृजन्तु शतेन पाशैरभिधेहि वरुणैनं माते मोच्य नृतवान् नृचक्षः आस्ताञ्जाल्म उदरं श्रंसयित्वा कोश इव बन्धः पारिकृत्यमानः यः साम्यो वरुणो यो व्याम्यो यः सन्देश्यो वरुणो यो विदेश्यः यो दैवो वरुणो यश्च मानुषः तैस्त्वा सर्वैरभिष्यामि पाशैरसावामुष्यायणामुष्याः पुत्र तानु ते सर्वाननुसन्देशामि ईशानान्त्वा भेषजानामुज्येष आरभामहे चक्रे सहस्रवीर्यं सर्वस्मा ओषधे त्वा सत्यजितं शपथया वाणीं समानां पुनः सराम् सर्वासमह्योषाधीरितो नः पारयादिति याशशापशपानेन याघमूरमादधे या रसस्य हरणाय जातमारेभेदो गमत्तु सा यान्ते चक्रुरामे पात्रे याञ्चक्रुर्नीललोहिते आमे मांसे कृत्या याञ्चक्रुस्तया कृत्या कृतो जहि
दौ स्वप्न्यं दौर्जीवित्यं रक्षो अभुवामरायः दुर्नाम्नी सर्वा दुर्वाचस्ता अस्मन्नाशयामसि चोधामारं दृष्णामारमभूतामनपत्यताम् अपामार्गत्वया वयं सर्वं तदपामृज्महे तृष्णामारं शोधामारमधो अक्षपराजयम् अपामार्गत्वया वयं सर्वं तदपामृज्महे अपामार्ग ओषधीनां सर्वासामेकयद्वशी तेन ते मृज्मास्थितमधत्वमागधश्चर समञ्ज्योतिस्सूर्येणान्हारात्रि समावधि कृणोमि सद्यमूतये रसासन्दकृत्वारीः यो देवा कृत्यां कृत्वा हरादविदुषो गृहं वत्सो धारुरेव मातरन्तं प्रत्यगुपपद्यताम् अमा कृत्वा पाप्मानं यस्तेनान्यं जिघांसति अश्मानस्तस्यां दग्धायां बहुलाः पटकारि कृति सहस्रधामनविशेखान् विग्रीवाञ्चायया त्वम् प्रतिस्म चक्रुषे कृत्यां प्रियां प्रियावते हर अनया मोषध्या सर्वा कृत्या अदूदुषम् यां क्षेत्रे चक्रुर्यां गोषुयां वाते पुरुषेषु यश्चकार न शशाक कर्तुं शश्रे पादमङ्गुरिं चकार भद्रमस्मभ्यामात्मने तपानन्तु सह अपामार्गोपमार्ष्टु क्षेत्रियं शपदश्चयः अपाहायातु धानीरपसर्वा अरायाः अपमृज्यायातु धानानपसर्वा अरायाः अपामार्गत्वया वयं सर्वं तदपामृज्महे उतो अस्य बन्धुकृदुतो आसिनुजामि कृत उतो कृत्या कृतः प्रजान्नडमिवा छिन्धिवार्षिकम् ब्राह्मणेन पर्युक्ताशि कण्वेन नार्षदेन सेने वैषित्रिषीमतीन तत्र भयमस्ति यत्र प्राप्नोष्योषधे अग्रामेष्योषधीनां ज्योतिषेवाभिदीपयन् उदत्रादासि पाकस्यातो हन्तासि रक्षसः यदो देवा असुरांस्त्वयाग्रे निरकुर्वत ततस्त्वमध्योषधे पामार्गो अजायथाः विविन्दति षडशाखा विविन्दन्नामदे पिता प्रत्यग् विभिन्धित्वं तयो अस्माम् अभिदासति असद्भूम्या समभवत्तद्यामेति महद्व्यजः तद्वै ततो विदूपायत् प्रत्यग् कर्तारामृच्छतु प्रत्यं हि सम्बभूविध प्रतीचीना फलस्त्वम् सर्वान्मच्छपथाधिवरीयो यावयावधम् शपेन मा परिपाहि सहस्रेण विरक्षमा इन्द्रस्ते विरुधाम्बद उग्र ओज्मानमादधत् आपश्यति प्रतिपश्यति परापश्यति पश्यति दिवामन्तरिक्षमाद्भूमिं सर्वं तद्देवि पश्यति तिस्रो दिवस्तिस्रः पृथिवी षड्क्षेमाः प्रदेशः पृथग् त्वयाहं सर्वा भूतानि पश्यानि देव्योषधे दिव्यस्या सुपर्णस्य तस्याः शिखनीनीका सा भूमिमारुरोहित वह्यं श्रान्तावधूरिव तां मे सहस्राक्षो देवो दक्षिणे हस्त आदधत् तयाहं सर्वं पश्यामि यश्च शूद्र उदार्याः आविष्क्रेणुष्वरूपाणि यमात्मानमपगूहताः अथो सहस्रचक्षो त्वं प्रतिपश्याः किमीदिनः दर्शय मायातु धानान् दर्शय यातु धान्याः पिशाचान् सर्वान् दर्शयेति त्वारभोषधे कश्यपस्य चक्षुरसि शून्याश्च चतुरक्ष्याः
विद्रे सूर्यमिव सर्वन्तम् पेशाचन्द्रस्कारः उदग्रभं परिपाणाद्यादुधानं किमीदिनम् तेनाहं सर्वं पश्यामि दशूद्रमुदार्यम् यो अन्तरिक्षेण पतति वञ्यश्चाति सर्पादि भूमि यो मन्याते नाथं तं पिशाचं प्रदर्शय आगावो अग्मन्नुत भद्रमक्रं सीदन्तु गोष्ठेरणयन्त्वस्मे प्रजावतिः पुरुरूपा इह स्युरिन्द्राय पूर्वीरुषसो दुहानाः इन्द्रो यज्वाने गृणते च शिक्षात उपेद्दादादिनस्वमूषायति भूयो भूयो रयिमिदस्य वर्धयन्नभिन्नेखिल्ये निदधाति देवयुम् न ता नाशन्ति न दभाति तस्कारो नासामामित्रो व्यतिरादधर्षति देवांश्चयाभिर्यजते ददाति च जोगिताभिस्सजते गोपादिः सह न ता अर्वा रेणुकाकाटोष्णुतेन संस्कृतत्रमुपायन्ति ता अभि उरुगायमभायन्तस्य ता अनुगावोमर्तस्य विचारन्ति यज्वानः गावो भगो गाव इन्द्रो मयिच्छाद् गावः सोमस्य प्रथमस्य भक्षः इमाया गावः स जानास इन्द्रा इच्छामि हृदा मनसा चिदिन्द्रम् यूयं गावो मेद यथा कृषञ्चिद श्रीरं कृणुधा सुप्रतीकम् भद्रं गृहं कृणुत भद्रवाचो बृहद् वो वया उच्यते सभासु प्रजावति सूयवासे रुषन्ति शुद्धा अपस्सु प्रपाणे पिबन्तीः मावस्तेन ईषतमाघं सः परिवो रुद्रस्य हेतृवृणक्तु इममिन्द्रवर्धय क्षत्रियम् इमं विषामेकवृषं क्रेणु त्वम् निरमित्रान कृणु यस्य सर्वांस्तान् रन्धयास्मा अहमुत्तरेषु एमं भाज ग्रामे अश्वेषु गोषु निष्टं भाजयो अमित्रो अस्य वर्ष्मक्षत्राणामयमस्तु राजेन्द्रशत्रुं रन्धय सर्वामस्मै अयमस्तु धनापतिर्धनानामयं विषां विष्पतिरस्तु राजा अस्मिन्निन्द्रमहिवर्चांसि धेयवर्चसङ्कृणुहि शत्रुमस्य अस्मै द्या वा पृथिवी भूरि वा मन्दुहाताम् घर्मदुघे वधेनो अयम् राजा प्रिय इन्द्रस्य भूयात् प्रियो गवामोषाधीनाम् पशूनाम् युनजमेद उत्तरावन्तमिन्द्रं येन जयन्ति न पराजयन्ते यस्त्वाकरादेकवृषं जनानामुतराज्ञामुत्तमं मानवानाम् उत्तारस्त्वमधारेते सपत्ना एके च राजन् प्रदेशत्रवस्ते एकवृष इन्द्र सखा जिगीवाञ्छत्रूयतामाभरा भोजनानि सिंहप्रातीको विशो अद्य सर्वाव्याघ्रप्रातीको वा बाधस्वशत्रून् एकवृष इन्द्र सखा जिगीवाञ्छत्रूयतामाखीदा भोजनानि अग्नेर्मन्वे प्रथमस्य प्रचेतसः पाञ्चजन्यस्य बहुधायमिन्दते विशो विषः प्रविशिवां सामीमहेशनो मुञ्चत्वं हासः यथा हव्यं वहासि जातवेदो यथा यज्ञं कल्पयासि प्रजानन् एवा देवेभ्यः सुमतिर्न आवाहसनो मुञ्चत्वं हासः यामन् यामन्नुपायुक्तं वहिष्ठं कर्मन् कर्मन्नाभागम् अग्निमीडे रक्षोहणं यज्ञवृधं हृदाहूतं सनो मुञ्चत्वं हासः सुजातं जातवेदसमग्निं वैश्वानरं विभुं हव्यवाहं हवामहे सनो मुञ्चत्वं हासः येन ऋषायो बलमद्योदयन्नुजा येनासुराणामयोवन्तमायाः येनाग्निना पणीनिन्द्रो जगाय सनो मुञ्चत्वं हासः येन देवामृतामन्वविन्दन् येनौषाधीर्मधुमतीरकृण्वन् येन देवा स्वारभरन् सनो मुञ्चत्वं हासः
यस्येदं प्रदेशे यद्विरोचते यज्जातं जानितव्यञ्च केवलम् सौम्यग्निर्नाथितो जो हवेमिशनो मुञ्चत्वं हासः इन्द्रस्य मन्महेशश्वदिदस्य मन्महे वृत्रघ्नस्तोमा उपामेम आगुः यो दाशुषः सुकृतो हवमेति सनो मुञ्चत्वं हासः य उग्रीणामुग्रबाहुर्ययुर्यो दानवानां बलमारुरोजा येनाजिता सिन्धावो येन गावस्सनो मुञ्चत्वं हासः यश्चर्षणि प्रोवृषभः स्वर्विद्यस्मै ग्रावाणः प्रवदन्ति नृम्णम् यस्याध्वरः सप्त होतामधिष्ठः सनो मुञ्चत्वं हासः यस्यावशास ऋषभास उक्षणो यस्मै मीयन्ते स्वरावस्वर्विदे यस्मै शुक्रः पवादे ब्रह्मा शुम्भितः सनो मुञ्चत्वं हासः यस्य जुष्टिं सोमिनः कामयन्ते यं हवन्त इषु मन्दङ्गविष्टौ यस्मिन्नर्कशिश्रिये यस्मिन्नोजः सनो मुञ्चत्वं हासः यः प्रथमः कर्म कृत्यायजज्ञे यस्य वीर्यं प्रथमस्यानुबुद्धम् यः प्रथमः कर्म कृत्यायजज्ञे यस्य वीर्यं प्रथमस्यानुबुद्धम् येनोद्यातो वज्रोऽभ्यायता हिंसनो मुञ्चत्वं हासः यः सङ्ग्रामान्नयति संयुधे वशी यः पुष्टानि संसृजति द्वयानि स्तौमीन्द्रन्नाथितो जो हवीमि सनो मुञ्चत्वं हासः वायो सवितुर्विदधानि मन्महे यावात्मन्वद्विषधो यौ च रक्षाथः यौ विश्वस्य परिभूवा भूवधस्तौ नो मुञ्चतमं हासः ययोः सङ्ख्याता वरिमा पार्थिवानि याभ्यां रजो युपितमन्तरिक्षे ययो प्रायन्नान्वानशेकश्चनतौ नो मुञ्चतमं हासः तवौ व्रते निवेशन्ते जनाः स्वस्तयुधि ते प्रेरते चित्रभानौ युवं वायो सविता च भुवनानि रक्षतस्तौ नो मुञ्चतमं हासः अपेतो वायो सविता च दुष्कृतमपरक्षां शिशिमेदां च सेधतम् संह्यूर्जया सृजतः सम्बलेन तौ नो मुञ्चतमं हासः रयिं मे पोषं सवितो तवायुस्तनू दक्षमासु वदां सुषेवम् अयक्ष्मतातिं महा इह धत्तं तौ नो मुञ्चतमं हासः प्रसुमतिं सवितर्वाय ऊतये महस्वन्तं मत्सरं मादयाथः अर्वाग्वामस्य प्रवतो नियच्छदन्तौ नो मुञ्चतमं हासः उपश्रेष्ठानाशिषो देवयोर्धामन्नस्थिरन् सौमि देवं सवितारं च वायुन्तौ नो मुञ्चतमं हासः मन्वे वान्द्या वा पृथिवी सुभोजसौ सचेतसौ ये अप्रथेथाममिता योजनानि प्रतिष्ठे ह्यभावतं वसूनां तेन मुञ्चतमं हासः प्रतिष्ठे ह्यभावतं वसूनां प्रवृद्धे देवी सुभगे उरुचि द्या वा पृथिवी भवतं मे स्यो नेतेन मुञ्चतमं हासः असन्तापे सुतपासौ हुवेहमुर्वेगं भीरेकविभिर्नमस्ये द्या वा पृथिवी भवतं मे स्यो नेतेन मुञ्चतमं हासः ये अमृतं विभृतो ये हवींषि ये श्रोत्या विभृतो ये मानुष्यान् द्या वा पृथिवी भवतं मे स्यो नेतेन मुञ्चतमं हासः ये उश्रिया विभृतो ये वनस्पतीन्ययोर्वा विश्वा भुवनान्यन्तः द्या वा पृथिवी भवतं मे स्यो नेतेन मुञ्चतमं हासः ये कीलालेन तर्पयाथो ये घृतेन याभ्यामृतेन किञ्चन शक्नुवन्ति द्या वा पृथिवी भवतं मे स्यो नेतेन मुञ्चतमं हासः यन्मेदमाभिशोचाति येन येन वा घृतं पौरुषे यान्न दैवाद् स्तौमि द्या वा पृथिवीनाथितो जो हवीमि तेन मुञ्चतमं हासः मरुतामन्वेऽधि मे ब्रुवन्तु प्रेमं वाजं वाजः सा ते अरवन्तु
आशूनि वसुयमानह्वउदयेते नो मुञ्चन्त्वं हासः उत्समक्षेतं व्यजन्ति ये सदाय आसिञ्चन्ति रसमोषाधीषु पुरोदधे मरुदः पृष्णे मातृंस्ते नो मुञ्चन्त्वं हासः पयोधेनूनां रसमोषाधीनां जवमर्वताङ्गवयो य इन्वाथ षड्मा भावन्तु मरुतो नस्यो नास्ते नो मुञ्चन्त्वं हासः अपस्सा मुद्रा दिवमुद्वाहन्ति दिवस्पृथिवीमभि ये सृजन्ति ये अध्विरीशानामरुतश्चरन्ति तेनो मुञ्चन्त्वं हासः ये कीलालेन तर्पयन्ति ये घृतेन ये वावयो मेधसा संसृजन्ति ये अध्विरीशानामरुतो वर्षयन्ति तेनो मुञ्चन्त्वं हासः यदीदिदं मारुतो मारुतेन यदि देवादैव्येनेदृगारा यूयमीषिद्धेवसवस्तस्य निष्कृतेस्तेनो मुञ्चन्त्वं हासः तिग्ममनीकं विदितं सहस्वन्मारुतं शरदः वृतनासूग्रम् स्तौमि मरुतो नाथितो जो हविमितेनो मुञ्चन्त्वं हासः भवा शर्वौ मन्वे भान्तस्या वित्तङ्गयोर्वामिदं प्रदिश यद्विरोचते यावस्येषाधेद्विपदो यौ च दुष्पदस्तौ नो मुञ्चतमं हासः ययोरभ्यध्व उत यद्दूरे चिद्यौ वीदिता विषुभृतामसिष्ठौ यावस्येषाधेद्विपदो यौ च दुष्पदस्तौ नो मुञ्चतमं हासः सहस्राक्षौ वृतहणाहुवे हन्दूरे गव्यूदी सुवर्णेऽग्रौ यावस्येषाधेद्विपदो यौ चतुष्पदस्तौ नो मुञ्चतमं हासः यावारे भाधे बहुसागमग्रे प्रचेतस्राष्ट्रमभिभाञ्जनेषु यावस्येषाधेद्विपदो यौ चतुष्पदस्तौ नो मुञ्चतमं हासः ययोर्वधान्नापपद्यते कश्चनान्तरदेवेषूतमानुषेषु यावस्येषाधेद्विपदो यौ चतुष्पदस्तौ नो मुञ्चतमं हासः यः कृत्या कृण्मूलकृद्यातुधानो नितस्मिन् दत्तं वज्रामुग्रौ यावस्येषाधेद्विपदो यौ चतुष्पदस्तौ नो मुञ्चतमं हासः अधीनो ब्रूतं वृतनासूग्रौ संवज्रेण सृजनं यः किमिति स्तौमि भवा शर्वौ नाथितो जो हविमितौ नो मुञ्चतमं हासः मन्वे वा मित्रावरुणावृतावृधौ सचेतसौ दृष्वाणो यौनुदेथे प्रसद्या वा नमवाधो भरेषु तौ नो मुञ्चतमं हासः सचेतसौ दृष्वाणो यौनुदेथे प्रसत्या वा नमवाथो भरेषु यौ गच्छाथो न चक्षासौ बभ्रुणासुतन्तौ नो मुञ्चतमं हासः यावङ्गीरसमवाथो यावगस्तिं मित्रावरुणा च मदग्निमत्रिं यौ कश्यपमवाथो यौ वसिष्ठं तौ नो मुञ्चतमं हासः यौ श्यावाश्वमवाधो वध्यश्वं मित्रावरुणापुरुमीढमत्रिं यौ विमदमवाधः सप्तवध्रिं तौ नो मुञ्चतमं हासः यौ भरद्वाजमवाधो यौ गविष्ठीरं विश्वामित्रं वरुणमित्रकुत्सं यौ कक्षीवन्दमवाधः प्रोदकण्वन्तौ नो मुञ्चतमं हासः यौ मेधातिथिमवाधो यौ त्रिशोकं मित्रावरुणाभूषणां काव्यं यौ यौ गोतममवाधः प्रोतमुद्गालन्तौ नो मुञ्चतमं हासः ययो रथः सत्यवर्त्मर्जुरश्मिर्मिथुयाचरन्तमभियाति दूषयन् स्तौमि मित्रावरुणौ नाथितो जो हविमितौ नो मुञ्चतमं हासः अहं रुद्रेभिर्वसुभिश्चराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणो भाभिभर्म्यहमिन्द्राग्नि अहमश्विनो भा अहं राष्ट्री सङ्गमानि वसूनां चिकीर्षी प्रथमा यज्ञियानां तां मा देवाव्यादतः पुरुत्रा भूरिस्तात्रां भूर्यावेशयन्तः अहमेव स्वयमिदं वदामि जुष्टं देवानामुतमानुषाणां
यं कामये तन्तामुग्रं क्रीणोमितं ब्रह्मानन्दमृषिं तं सुमेधाम् मया सोऽन्नामत्यो विपश्यति यः प्राणति ययीं शृणोत्युक्तम् अमन्तवो मान्तवो भक्ष्यन्ति श्रुतिश्रुतः श्रद्धेयं ते वदामि अहं रुद्राय धनुराता नोमि ब्रह्मद्विषे शरावे हन्तवाहु अञ्जनाय समदं कृणोमि हन्ध्यावा पृथिवी आविवेश अहं सोमामाहनसं बिभर्म्यहं दष्टारमुतपूषणं भगवम् अहं दधामि द्रवेणा विष्माते सुप्राव्याय यजमानाय सुन्वते अहं सुवे पितरामस्य मूर्धन् मम योनिरप्सु वा अन्तः समुद्रे ततो विदिष्ठे भुवनान् विश्वतामून्द्यां वर्ष्मणो वस्पृशामि अहमेव वाता इव प्रवाम्यारभमाणा भुवनान् विश्वा परो दिवा पर येन पृथिव्यै दावती महिम्ना सम्बभूव त्वया मन्यो सरथमारुजन्तो हर्षमाणा हर्षिता सोमरत्वन् तिग्मेष वायोधा संशिषाना उपप्रयन्तु नरो अग्निरूपाः अग्निरिव मन्यो त्विषितः साहस्वसेनानीर्णः सहुरे हूतये हत्वा यशत्रून् विभाजस्व वेद ओजो विमानो विमृधोनुदस्व सहस्वमन्योऽभिमादिमस्मै रुजन् मृडन् प्रमृडन् प्रेहि शत्रून् उग्रन्ते बाजो नन्वारो रुद्रे वशी वशन्नया सा एकजत्वम् एको बहूनामासि मन्य ईडिता विषं विषं युद्धाय संशेषाधि अकृत्तरुत्वयायुजा वयन्ति मन्दं घोषं विजयाय कृण्मसि विजेषकृतिन्द्रायवानवब्रवोऽस्माकं मन्यो अधिपाभावेह प्रियन्ते नामासहुरे गृणीमसि विद्मादमुत्संयता आबभूथ आभूत्या सहजा वज्रसायकसहो बिभर्षि सह भूत उत्तारम् कृत्वा नो मन्यो सह मेद्येधि महाधनस्य पुरुहूत संसृति संसृष्टं धनामुभयं समाक्रेतमस्मभ्यं धत्तां वरुणश्च मन्युः भियो दधाना हृदयेषु शत्रावः पराजितासो अपनिलायन्ताम् यस्ते मन्यो विधत् वज्रसायकसह ओजः पुष्यादि विश्वमानुष साह्यामदा समार्यन्तयायुजा वयं सहस्कृतेन सहसा सहस्वता मन्युरिन्द्रो मन्युरेवासा देवो मन्युर्होता वरुणो जातवेदाः मन्युर्विषा ईडते मानुषीर्याः पाहिनो मन्यो तपसा सजोषाः अभीः मन्यो तपसस्तवीयान्तपसायुजा विजाहि शत्रून् अमित्रः वृत्रः दस्युः च विश्वावसून्याभरा त्वन्नाः त्वं हि मन्योऽभिभूत्योजा स्वयम्भूर्भामो अभिमादिषा विश्वदर्शणिः सहूरिः सहीयानस्मासोजः प्रदानासुधेहि भागस्सन्न पपरेदो अस्मितवक्रत्वादविषस्य प्रदेतः तन्वा मन्यो अक्रतुरजीहीडाहं स्वातनोर्बलदा वा न एहि अयन्ते अस्मि प न ये खर्वाङ् प्रतीचीनः सहुरे विश्वदावन् मन्यो वज्रिन्नभिनावावृत्स्वहनावदस्यो मृतवोऽध्यापेः अभिप्रेहि दक्षिणतो भवानोधावृत्राणि जङ्घनावभूरि जुहोमीते धरुणं मधवो अग्रामुभावोपांशु प्रथमापि भाव अपानश्रोषु च दघमग्नेषु शुग्ध्यारयिम् अपानश्रोषु च दघम् सुक्षेत्रियासु गातु यावासूया च यजामहे अपानश्रोषु च दघम् प्रयदबन्धिष्ठ येषाम् प्रास्माकाशश्च सूरयः अपानश्रोषु च दघम् प्रयत्ते अग्ने सूरयो जाये महि प्रते वयम् अपानश्रोषु च दघम् प्रयदग्ने सहस्वतो विश्वतो यन्ति भानवाः अपानश्रोषु च दघम्
त्वं हि विश्वतो मुख विश्वतः परिभूरसि अपानश्रोषो जदघम् द्विषो नो विश्वतो मुखातीनावेव पारय अपानश्रोषो जदघम् स नः सिन्धुमिव नावाति परषा स्वस्तये अपानश्रोषो जदघम् ब्रह्मास्य शीर्षं बृहदस्य पृष्ठं वामदेव्यमुदरामोदनस्य छन्दांसि पक्षो मुखामस्य सत्यं विष्टारी जातस्तपसोधि यज्ञः अनस्ताः भूताः पवनेन शुद्धा शुचाय शुचिमपीयन्ति लोकम् नैषां शिश्नं प्रदाहति जातवेदा स्वर्गे लोके बहुस्त्रैणामेषाम् विष्टारिणामोदनं ये पचन्ति नैनानवर्तिः सजते कदाचन आस्ते यम उपायाति देवान् सङ्गं धर्वैर्मादते सोम्येभिः विष्टारिणामोदनं ये पचन्ति नैनान्यमः परिमुष्णातिरेताः रथीः भूत्वा रथया न ईयते पक्षीः भूत्वा दिदिवत्समेः एष यज्ञानां वितातो वहिष्ठो विष्टारिणं भक्त्वा दिवमाविवेश आण्डीकं कुमोदं सन्तानोदिभिषं शालूकं शफाकोमुदारी एतास्त्वाधारा उपायन्त सर्वाः स्वर्गे लोके मधुमत्पिन्वामाना उपत्वा तिष्ठन्तु पुष्करिणी समन्दाः घृतहरा दामधुकूलासुरोदकाः क्षीरेण पूर्णा उदकेन दध्ना एतास्त्वाधारा उपायन्तु सर्वाः स्वर्गे लोके मधुमत्पिन्वामाना उपत्वा तिष्ठन्तु पुष्करिणी समन्दाः चतुरः कुम्भांश्चतुर्धा ददामि क्षीरेण पूर्णाम् उदकेन दध्ना एतास्त्वाधारा उपायन्तु सर्वाः स्वर्गे लोके मधुमत्पिन्वमाना उपत्वा तिष्ठन्तु पुष्करिणी समन्दाः इममोदनन्निदादे ब्राह्मणेषु विष्टारिणं लोकजितं स्वर्गम् समेमाक्षेष्टस्वधया पिन्वमानो विश्वरूपाधेनुः कामदुघाने अस्तु यमोदनं प्रथमजारितस्य प्रजापतिस्तपसा ब्रह्मणे पचत यो लोकानां विधृतृणाभिरेषात्तेनोदनेनातीतराणि मृत्युम् येनातारन्भूतकृतोति मृत्युं यमन्वविन्दन् तपसाश्रमेण यं पपाच ब्रह्मणे ब्रह्मपूर्वं तेनोदनेनातीतराणि मृत्युम् यो दाधार पृथिवी विश्वभोजसंयो अन्तरिक्षमाप्रेणाद्रसेन यो अस्तभनाद्दिवामूर्ध्वो माहिम्नातेनोदनेनातीतराणि मृत्युम् यस्मान्मासा निर्मितास्त्रिंशदारा संवत्सरो यस्मान्निर्मितो द्वादशारः अहोरात्रायं पारयन्तो नापुस्तेनोदनेनातीतराणि मृत्युम् यः प्राणदः प्राणदवान् बभूव यस्मै लोकाघृतवन्तमन्ताक्षरन्ति ज्योतिषमदेः प्रदेशो यस्य सर्वास्तेनोदनेनातीतराणि मृत्युम् यस्मात् पक्वादमृतं सम्बभूव योगायत्र्या अधिपतिर्बभूव यस्मिन्वेदानिहिता विश्वरूपास्तेनोदनेनातीतराणि मृत्युम् अवबाधे द्विषन्तं देवपीयं सपत्नाये मे पते भावन्तु ब्रह्मौदनं विश्वजितं भजामि शृण्वन्तु मे श्रद्दधानस्य देवाः तान् सत्यौजाः प्रदात्वग्निर्वैश्वानरो वृषा यो नो दुरस्याद्दिप्साच्चाथो यो नो रातियात् यो नो दिप्सत दिप्सतो दिप्सातो यश्च दिप्सति वैश्वानरस्य दंष्ट्रायोरग्निरपि दधामितम् य आगरे मृगयन्ते प्रतिक्रोशे मावास्ये क्रव्यादो अन्यान् दिप्सादः सर्वांस्तान् सहसा सहे सहे पिशाचान् सहसैषान् द्रवीणं ददे
सर्वान् दुरस्य दोहन्विषम् आकूतिर्ध्यताम् ये देवास्ते न हासन्ते सूर्येण मिमते जवम् नदीषु पर्वतेषु ये सन्तैः पशुभिर्विदे तपानो अस्मि पिशाचानां व्याघ्ररोमादामिव श्वानसिंहमिव दृष्ट्वा तेन विन्दन्तेऽन्यञ्जानम् न पिशाचैः संशक्नोति नस्तेनैर्न वानरगुभिः पिशाचास्तस्मान्नश्यन्ति यमहङ्ग्रामामाविषे यङ्ग्रामामाविशता इदमुग्रं सहो मम पिशाचास्तस्मान्नश्यन्ति न पापमुपजानते ये मा क्रोधयन्ति लपिता हस्तिनं मशका इव तानहं मन्ये दुर्हिताञ्जने अल्पाशयूनिव अभितन्निर्रेतिर्धत्तामश्वमिवाश्वाभिधान्या मल्वो यो मह्यं क्रुध्याति सौपाशान्नमुच्यते त्वया पूर्वमधर्वाणो जघ्नो रक्षांसि ओषधे त्वया जघानकश्यपस्त्वया कण्वो अगस्त्याः त्वया वयमप्सरसो गन्धर्वांश्चातयामहे अजाशिङ्यज रक्षः सर्वान् गन्धेन नाशय न दीयन् त्वप्सरसोपान्तारमावश्वसम् गुल्गुलोः पीलानवद्योक्षगन्धेः प्रमन्दमि तत्परे तापसरसः प्रतिबुद्धा अभूतन यत्राश्वत्थान्यग्रोधा महावृक्षाः श्रीखण्डिनः तत्परे तापसरसः प्रतिबुद्धा अभूतन यत्र वः प्रेङ्घा हरितार्जुना उत यत्र घाटा कर्कर्यः संवदन्ति तत्परे तापसरसः प्रतिबुद्धा अभूतन एयमागन्नोषाधीनां विरुधां वीर्यावती अजशृङ्गाराटकीतीक्ष्णशृङ्गी वृषदो आनृत्यात श्रीखण्डिनो गन्धर्वस्याप्सरापतेः भिनति मे मुष्कावपि यामिषेपाः भीमा इन्द्रस्य हेतयः शतमृष्टिरायस्मैः ताभिर्हविरदान् गन्धर्वानावकादान् वृषदो भीमा इन्द्रस्य हेतयः शतमृष्टिर्हिरण्यैः ताभिर्हविरदान् गन्धर्वानावकादान् वृषदो अवकादानाभिशोचानप्सुज्योतयमामकान् पिशाचान् सर्वानोषधे प्रमृणीः सहस्वच श्वेवैकः कपिरिवैकः कुमारः सर्वकेशकः प्रियो दृश इव भूत्वा गन्धर्वः सजते स्त्रियस्तमितो नाशयामसि ब्रह्मण वीर्यावता जाया इद्वो अप्सरसो गन्धर्वाः पदयो यूयम् अपाधावता मर्त्या मर्त्यान्मासजध्वम् उद्भिन्दतीं सञ्जयन्तीमप्सरां साधु देविनीं ग्लहे कृतानि कृण्वानामप्सरां तामिह हुवे विजिन्वतीमा किरन्तीमप्सरां साधु देविनीं ग्लहे कृतानि गृह्णानामप्सरां तामिह हुवे यायैः परिनृत्यत्या ददानाकृतं ग्लहाद् सा नः कृतानि शीषति प्रहामाप्नोतु मायया सा नः वयस्वत्यैतु मानो जयेषुरिदं धनम् या अक्षेषु प्रमोदं तेषु चङ्क्रोधं च बिभ्राति आनन्दिनीं प्रमोदिनीमप्सरां तामिह हुवे सूर्यस्य रश्मीननुयाः सञ्चरन्ति मरीचीर्वाया मानु सञ्चरन्ति
यासामृषभो दूरतो वाजिनीवान् सद्यः सर्वान् लोकान् पर्ययति रक्षन् ऐतुहोमामि मञ्जूषाणोऽन्तरिक्षेण सह वाजिनीवान् अन्तरिक्षेण सह वाजिनीवन् कर्कीं वत्सामिह रक्षवाजिन् इमे ते स्तोका बहुला ह्यर्वाङ्गीयन्ते कर्कीहते मनोस्तु अन्तरिक्षेण सह वाजिनीवन् कर्कीं वत्सामिह रक्षवाजिन् अयं घासो अयं व्रज इह वत्सान्नि बध्नीमः यथा नाम वयीष्महे स्वाहा पृथिव्यामग्नये समानमन्सार्द्रोद् यथा पृथिव्यामग्नये समानामन्ने वा मह्यं सन्नमः सन्नामन्दु पृथिवी धेनुस्तस्या अग्निर्वत्सः सा मेऽग्निना वत्सेनेष मूर्धं कामन्दुहाम् आयुः प्रथमं व्रजाम् ओषं रयिं स्वाहा अन्तरिक्षे वायवे समानमन्सार्ध्नोद् अन्धान्तरिक्षे वायवे समनामन्ने वा मह्यं सन्नमः सन्नामन्दु अन्तरिक्षे वायवे समानमन्सार्ध्नोद् यथान्तरिक्षे वायवे समनामन्ने वा मह्यं सन्नमः सन्नामन्दु अन्तरिक्षं धेनुस्तस्या वायुर्वत्सः सा मे वायुना वत्सेनेष मूर्झं कामन्दुहाम् आयुः प्रथमं व्रजां पोषं रयिं स्वाहा दिव्या द्वितीयाय समानमन्सार्ध्नोद् यथा दिव्यादित्याय समनामन्ने वा मह्यं सन्नमस्सन्नामन्दु द्यौर्धेनुस्तस्या आदित्यो वत्सः सामा आदित्येन वत्सेनेष मूर्धं कामन्दुहाम् आयुः प्रथमं व्रजां पोषं रयिं स्वाहा दिक्षु चन्द्राय समानमन्स आर्ध्नोद् यथा दिक्षु चन्द्राय समनामन्ने वा मह्यं सन्नमः सन्नामन्दु दिशो धेनवस्तासां चन्द्रो वत्सः तामे चन्द्रेण वत्सेनेष मूर्झं कामन्दुहाम् आयुः प्रथमं व्रजां पोषं रयिं स्वाहा अग्नावग्निश्चारधिप्रविष्टर्षीणां पुत्रो अभिषस्ति पावु नमस्कारेण नमसा तेजुहोमि मा देवानां मिथुया कर्मभागम् हृदा पूरं मनसा जातवेदो विश्वानि देववयुनानि विद्वान् सप्तास्यानि तव जातवेदस्तेभ्यो जुहोमि सजोषस्व हव्यम् ये पुरस्ता जुह्वादि जातवेदः प्राच्यात् दिशोऽभिदासन्त्यस्मान् अग्निमृत्वा ते पराञ्चो व्यथन्तां प्रत्यगेनान् प्रतिशरेणाहन्मि ये दक्षिणतो जुह्वादि जातवेदो दक्षिणाया दिशोऽभिदासन्त्यस्मान् यममृपाते पराञ्चो व्यथन्तां प्रत्यगेनान् प्रतिसरेणाहन्मि ये पश्चाज्जुह्वादिजातवेदः प्रतीच्या दिशोऽभिदासन्त्यस्मान् वरुणमृत्वा ते पराञ्चो व्यथन्तां प्रत्यगेनान् प्रतिसरेणाहन्मि य उत्तरतो जुह्वादिजातवेद उदीच्या दिशोऽभिदासन्त्यस्मान् सोमा मृत्वा ते पराञ्चो व्यथन्तां प्रत्यगेनान् प्रतिसरेणाहन्मि
येधस्ता जुह्वादि जातवेदो ध्रुवाया दिशोभिदासन्त्यस्मान् भूमि मृत्वा ते पराञ्चो व्यथन्ताम् प्रत्यगेनान् प्रतिसरेणाहन्मि येन्दरिक्षा जुह्वादि जातवेदो व्यध्वाया दिशोभिदासन्त्यस्मान् वायु मृत्वा ते पराञ्चो व्यथन्ताम् प्रत्यगेनान् प्रतिसरेणाहन्मि य उपरिष्टा जुह्वादि जातवेद ऊर्ध्वाया दिशोभिदासन्त्यस्मान् सूर्य मृत्वा ते पराञ्चो व्यथन्ताम् प्रत्यगेनान् प्रतिसरेणाहन्मि ये दिशामन्तरदेशेभ्यो जुह्वादि जातवेदः सर्वाभ्यो दिग्भ्योऽभिदासन्त्यस्मान् ब्रह्मर्त्वा ते पराञ्चो व्यथन्ताम् प्रत्यगेनान् प्रतिसरेणाहन्मि।